ओम अस्य श्रीमा सरस्वती देव्यै मंत्रस्य भगवत नारायण ऋषि अनुष्टुप् छन्दसि सरस्वती देवता ऐं ह्रीं देवताभ्यो बीजमन्त्रस्य अद्यस्मिन् पुष्पाञ्जलि मन्त्रेण विनियोगः। ओम ऐं ह्रीं भगवती मा सरस्वती देवकान्ते वाग्देवाय वाणी नमः। ओम धवलां नलिनां शास्ते कर्पूर धवलाङ्गिनी वन्दिता सिद्धि गन्धर्वे रचिता सुरदानवे। ओम श्वेतालां चन्दनां देवी भगवती सरस्वती सर्वविद्याप्रदे माता गृहाणां कुसुमाञ्जलि। मा सरस्वती देव्यै विद्यार्थे ध्याने ध्यायं आद्य मन्त्रेण विनियोगेन पुष्पाञ्जलि समर्पयामि। ଥରେ ପକା। श्वेताम्बराधरां देवी श्वेत पुष्प प्रशोभने वीणाधरां कृपा गृहाणां कुसुमाञ्जलि। श्वेतानां चन्दनां देवी भगवती सरस्वती सर्वविद्या प्रदे माता गृहाणां कुसुमाञ्जलि। द्वितीयार्थं पुष्पाञ्जलि मन्त्रस्य विनियोगे पुष्पाञ्जलि समर्पयामि। मम वन्दे वाणी जगद्धात्री श्वेत पद्मा कुमाङ्गमं श्वेत पद्मासनां देवी श्वेत हस्तानुलेपना श्वेताख्य सूत्रहस्ता च श्वेत गन्धानुलेपना श्वेत चन्दन चर्चिते गृहाणां कुसुमाञ्जलि। मा सरस्वती विद्यार्थे ध्याने ध्यायं शेषाग्रे पुष्पाञ्जलि समर्पयामि। ସମସ୍ତେ ଆଠେଇ ପ୍ରଣାମ କରେ।